यह ऋण मोचक मंगल स्तोत्र का दिव्य पाठ सुनने से दुख, दरिद्रता और कर्ज समाप्त हो जाते हैं। मंगल देव की कृपा से जीवन में सुख, धन और सफलता का प्रकाश फैल जाता है। श्री गणेशाय नमः। श्री मंगल ऋण मोचक स्तोत्रम् अंगारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं। ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत्। रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपवीतः रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः। यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः। इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अंगारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं। ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत्। रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपवीतः रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः। यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः। इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अंगारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं। ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत्। रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपवीतः रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः। यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः। इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अंगारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं। ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत्। रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपवीतः रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः। यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः। इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अंगारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं
धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत् रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपविता रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अङ्गारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत् रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपविता रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अङ्गारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत् रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपविता रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अङ्गारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत् रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपविता रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम् अङ्गारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत् रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपविता रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्।
श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम्। अङ्गारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं। ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत्। रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपवीतः रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः। यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः। इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीमङ्गलऋणमोचकस्तोत्रम्। अङ्गारकं महाभागं सर्वरोगपहारकं द्विसन्तं सर्वपापघ्नं धरण्यां शरणं मम। भूमेः पुत्रं महातेजं मङ्गलं मङ्गलप्रदं धर्मार्जितार्थदं नित्यं पृथ्वीं कृत्वा नमाम्यहं। ऋणरोगादिदुःखानि हन्ति मङ्गलदर्शनात् तस्मादेनं प्रयत्नेन सर्वकार्येषु पूजयेत्। रक्ताम्बरः रक्तवपुः किरीटी रक्तायुधो रक्तकृतोपवीतः रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितः। यः पठेत मङ्गलं नित्यं सर्वारिष्टविनाशनं ऋणमुक्तो धनं प्राप्तो जायते नात्र संशयः। इति श्रीनारदसंहितायां ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्।